ॐ श्री गणेशाय नमः। अथ पंचदेवतास्तोत्रम्। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः। विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम्। सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान्। एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु। अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः। विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम्। सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान्। एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु। अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यान् महौजसः। विष्णुशम्भो शिवा सूर्य
गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरि तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवासूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरि तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवासूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन
दुर्गाख्यान्नोम्यहं सुरान् कमनीयतनून् देवान् शिवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहं सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरि तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान्नोम्यहं सुरान् कमनीयतनून् देवान् शिवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरि तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान्नोम्यहं सुरान् कमनीयतनून् देवान् शिवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरि तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना
भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य
गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन
दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् शिवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहं सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् शिवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् शिवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना
भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य
गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवासूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवासूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्
कमनीयतनून् देवान् शिवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवा नमस्कृतान् वन्दे विशुद्धभावेन शाम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णुशम्भो शिवा सूर्य गणेशाख्या नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्या नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् शिवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्या नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधा पतन्तेषु भिदां दधाना भाषान्ताम् एव यतयोच्युताश्रमा।